शरीरे पाप्मनो हित्वा सर्वान् कामान् समश्नुत इति तस्यैष एव शारीर आत्मा यः पूर्वस्य तस्माद्वाये तस्माद्विज्ञानमयात् अन्योन्तरः आत्मानन्दमयः तेनैष पूर्णः स वा एष पुरुषविद एव तस्य पुरुषविदताम् अन्वयम् पुरुषविदः तस्य प्रियमेव शिरः मोदो दक्षिणपक्षः प्रमोद उत्तरपक्षः आनन्द आत्मा ब्रह्मपुच्छम् प्रतिष्ठा तदप्येष श्लोको भवति असन्नेव स भवति असद्ब्रह्मेति वेद अस्ति ब्रह्मेति चेद्वेद सन्तमेनं ततो विदुरिति तस्यैव शारीर आत्मा यः पूर्वस्य अथातोऽनुप्रश्नाः उता विद्वानुं लोकं प्रेत्य कश्चन गच्छति